ॐ श्रीललिता पञ्चरत्नम्। प्रातः स्मरामि ललितावदनारविन्दं बिम्बाधरं पृथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्लीं रक्ताङ्गुलीयलसदाङ्गुलिपल्लवाद्यां माणिक्यहेम वलयाङ्गदशोभमानां पुण्ड्रेक्षु चापकुसुमेषु श्रीनिर्दधानां प्रातर्नमामि ललिता चरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायकपूजनीयं पद्माङ्कुशध्वज सुदर्शनलाञ्छनाढ्यं प्रातस्तु वे परशिवां ललितां भवानीं त्रय्यन्तवेदविभवां करुणानवाद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विश्वेश्वरीं निगमवान् मनसातिदूरां प्रातर्वदामि ललिते तव्यौन्यनामा कामेश्वरीति कमलेति महेश्वरीति श्रीसाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यश्लोकपञ्चकमिदं ललिताम्बिकाया सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिते प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिं विद्यां श्रियं विमलसौख्यम् अनन्तकीर्तिम्।